ॐ नमो भगवते वासुदेवाय। श्रीगुरुचरणकमलेभ्यो नमः। अथ सप्तमोऽध्यायः। राजोवाच येन येनावतारेण भगवान् हरिरीश्वरः करोति कर्णरम्याणि मनोज्ञानि च नः प्रभो। यच्छृण्वतोपैत्यरतिर्वितृष्णा सत्वं च शुध्यत्यचिरेण पुंसः। भक्तिर्हरो तत्पुरुषे च सख्यं तदेव हारं वद मन्यसे चेत्। अथान्यदपि कृष्णस्य तोकाचरितमद्भुतम् मानुषं लोकमासाद्य तज्जातिमनुरुन्धतः। श्रीशुक उवाच कदाचिदोत्थानिककौतुकाप्लवे जन्मर्क्षयोगे समवेतयोषितां वादित्रगे तद्विजमन्त्रवाचकैश्चकार सूनोरभिषेचनं सति। नन्दस्य पत्नी कृतमज्जनादिकं विप्रैकृता स्वस्त्ययनं सुपूजितैः। अन्नाद्यवासहस्रगभीष्टधेनुभिः सञ्जातनिद्राक्षमशेषयच्छनैः। औत्थानिकोत्सुक्यमना मनस्विनी समागतान् पूजयति व्रजौकसः। नैवाशृणोद्वै रुदितं सुतस्य सा रुदन्स्तनार्थे चरणावुदक्षिपत्। अधशयानस्य शिशोरनोल्पक प्रबालमृद्विङ्घ्रिहतं व्यवर्तत। विध्वस्तनानारसकोप्यभाजनं व्यत्यस्तचक्राक्षविभिन्नकूबरं दृष्ट्वा यशोदा प्रमुखा व्रजस्त्रियः औत्थानिके कर्मणि या समागता। नन्दादयश्चाद्भुतदर्शनाकुला कथं स्वयं वै शकटं विपर्यगात्। ऊचुरव्यवसितमतेन गोपान् गोपीश्च बालकः रुदितानेन पादेन क्षिप्तमेतन्न संशयः। न ते श्रद्धधिरे गोपा बालभाषितमित्युत अप्रमेयं बलं तस्य बालकस्य न ते विदुः। रुदन्तं सुतमादाय यशोदाग्रह शङ्किता कृतस्वस्त्ययनं विप्रैः सूक्तैः स्तनमपाययत्। पूर्ववत् स्थापितं गोपैर्बलिभिः सपरिच्छदम् विप्रा हुत्वार्चयाञ्चक्रुर्दध्यक्षतकुशाम्बुभिः। ये सूया नृतदम्भिर्ष्या हिंसा मानविवर्जिता न तेषां सत्यशीलानामाशिषो विफलाकृता। इति बालकमादाय सामर्ग्यजुरुपाकृतैः जले पवित्रौषधिभिरभिषिच्य द्विजोत्तमैः। वाचयित्वा स्वस्त्ययनं नन्दगोपः समाहितः हुत्वा चाग्निं द्विजातिभ्यः प्रादादन्नं महागुणम्। गावः सर्वगुणोपेता वासहस्रगृक्ममालिनी आत्मजाभ्युदयार्थाय प्रादाते चान्वयुञ्जत। विप्रा मन्त्रविदो युक्तास्तैर्या प्रोक्तास्तथाशिषः ता निष्फला भविष्यन्ते न कदाचिदपि स्फुटम्। एकदारोहमारूढं लालयन्ते सुतं सते गरिमाणं शिशोर्वोढुं न सेहे गिरिकूटवत्। भूमो निधाय तं गोपे विस्मिता भारपीडिता महापुरुषमादध्यो जगतामास कर्मसु। दैत्यो नाम्ना तृणावर्ता कंसभृत्य प्रणोदितः चक्रवातस्वरूपेण जहारासेन्नमर्भकम्। गोकुलं सर्वमावृण्वन् मुष्णश्चक्षुंसि रेणुभिः ईरयन् सुमहाघोर शब्देन प्रदिशो दिशः। मुहूर्तमभवद्गोष्ठं रजसा तमसावृतम् सुतं यशोदा नापश्यत् तस्मिन्यस्तवती यतः। नापश्यत् कश्चनात्मानं परं चापि विमोहितः
तृणावर्तनिसृष्टाभिः शर्कराभिरुपद्रुतः इति खर्पवनचक्रपांशुवर्षे सुतपदवीमबलाभिलक्ष्य माता अतिकरुणमनुस्मरन्त्यशोचत् भुवि पतिता मृतवत्सका यथा गौ रुदितमन्निशम्य तत्र गोप्यो भृशमनुतप्तधियोऽश्रुपूर्णमुख्या रुरुदुरनुपलभ्य नन्दसूनुं पवन उपारत 500 वर्षवेगे तृणावर्तः शान्तरयो वात्यारूपधरो हरन् कृष्णं नभो गतो गन्तुं न शक्नोद्भूरिभारभृत् तामश्मानं मन्यमान आत्मनो गुरुमत्तया गले गृहीत उत्सृष्टुं न शक्नोदद्भुतार्भकम् गलग्रहणनिश्चेष्टो दैत्यो निर्गतलोचनः अव्यक्तरावो न्यपतत् सह बालो व्यसुर्व्रजे तमन्तरिक्षात् पतितं शिलायां विशीर्ण सर्वावयवं करालम् पुरं यथा रुद्रशरेण विद्धं स्त्रियो रुदत्यो ददृशो समेता प्रादाय मात्रे प्रतिहृत्य विस्मिता कृष्णं च तस्योरसिलम्बमानं तं स्वस्तिमन्तं पुरुषादनीतं विहाय सा मृत्युमुखात् प्रमुक्तम् गोप्यश्च गोपा किल नन्दमुख्या लब्ध्वा पुनः प्रापुरतीव मोदम् अहो पतात्यद्भुतमेष राक्षसा बालो निवृत्तिं गमितोऽभ्यगात् पुनः हिंस्रस्वपापेन विहिंसितः खलः साधु समत्वेन भयाद् विमुच्यते किं नस्तपश्चीर्णमधोक्षजार्चनं पूर्तेष्टदत्तमुतभूतसौहृदं यत्सम्परेतः पुनरेव बालको दिष्ट्या स्वबन्धून् प्रणयन्नुपस्थितः दृष्ट्वाद्भुतानि बहुशो नन्दगोपो बृहद्वने वसुदेववचो भूयो मानयामास विस्मितः एकदार्भकमादाय स्वाङ्कमारोप्य भामिनी प्रस्नुतं पाययामास स्तनं स्नेहपरिप्लुता पीतप्रायस्य जननी सा तस्य रुचिरस्मितं मुखं लालयति राजन् जृम्भतो ददृशे इदम् खं रोदसी ज्योतिरनेकमाशा सूर्येन्दुवह्निः श्वसनाम्बुधिश्च द्वीपान्नगास्तद्दुहितृर्वनानि भूतानि यानि स्थिरजङ्गमानि सा वीक्ष्य विश्वं सहसा राजन् सञ्जातवेपथो सम्मील्य मृगशावाक्षी नेत्रे आसीत् सुविस्मिता। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे तृणावर्तमोक्षो नाम सप्तमो पारायणो भगवते श्रीमन्नारायणार्पणमस्तु।